ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। कृपालक्ष्मी नमस्तुभ्यं कृष्णपत्नी नमोऽस्तु ते। कृपां देहि दयां देहि गरुडध्वजवल्लभे। ॐ ह्रीं श्रीं ह्रीं कृपालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। कृपालक्ष्मी नमस्तुभ्यं कृष्णपत्नी नमोऽस्तु ते। कृपां देहि दयां देहि गरुडध्वजवल्लभे। ॐ ह्रीं श्रीं ह्रीं कृपालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। कृपालक्ष्मी नमस्तुभ्यं कृष्णपत्नी नमोऽस्तु ते। कृपां देहि दयां देहि गरुडध्वजवल्लभे। ॐ ह्रीं श्रीं ह्रीं कृपालक्ष्म्यै नमः।